प्रधानमंत्री नरेन्द्र मोदी अद्य बांग्लादेशस्य द्विदिवसीय यात्रायै प्रस्थास्यति। भारत-बांग्लादेशयोः राजनयिकसम्बन्धानां 50 वर्षपूर्तिम् अभिलक्ष्य इयं यात्रा। उभयोः देशयोः सम्बन्धानां मध्ये नूतनाध्यायस्य प्रवर्तनम्। द्विदिवसीये यात्रा प्रसंगे प्रधानमंत्री मोदी बांग्लादेशस्य प्रधानमन्त्रिपदासीनया शेख हसीना वर्यया समं द्विपक्षीयाः वार्ताः समाचरिष्यति। नैकानि सन्धिपत्राणि हस्ताक्षरिष्यन्ते। श्रीमोदी सर्वादौ राष्ट्रिय स्मारकम् उपेत्य वीरभटेभ्यः श्रद्धाञ्जलिम् अर्पयिष्यति। भाजपा नेता अमित शाहः असमे निर्वाचनस्य द्वितीयचरणाय प्रचारं करिष्यति। पश्चिमबंगाले विधानसभा निर्वाचनानां षष्ठचरणाय अधिसूचना अद्य प्रख्यापयिष्यते। चतुर्थचरणाय नामाङ्कन परावर्तनस्य अन्तिमो दिनाङ्कः अद्य। शनिवासरे पश्चिमबंगालस्य 30 आसनेभ्यः मतदानम्। संसदः आयव्ययपत्रकसत्रं गतदिने समाप्तम्। देशे साम्प्रतं यावत् प्रायः 5.5 कोटि जनाः सूच्यौषधं प्राप्तवन्तः। विगतासु 24 होरासु 20,000 15 लक्ष जनानां सूच्यौषधीकरणम्। भारत इंग्लैण्डयोर्मध्ये द्वितीया एकदिवसीया स्पर्धा अद्य पुणे नगरे। दलनायकस्य विराट कोहलिनः नेतृत्वे दलं श्रृङ्खलां जेतुं प्रयतिष्यते। इंग्लैण्डदलमपि विजयाय कटिबद्धम्। अभिवादये, अहमस्मि लता। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणे। अस्मिन् अथ वार्ताः। प्रधानमंत्री नरेन्द्र मोदी अद्य बांग्लादेशस्य द्विदिवसीय यात्रायै प्रस्थास्यति। कोरोना महामार्याः अनन्तरं प्रधानमन्त्रिणः प्रथमेयं विदेशयात्रा वर्तते। बांग्लादेशः स्वीय मुक्तिसंग्रामस्य स्वर्णजयन्त्युत्सवं परिपालयति। अवधेयं यत् बांग्लादेशस्य प्रधानमन्त्रिणः शेख हसीना वर्यायाः निमन्त्रणं स्वीकृत्य प्रधानमन्त्रिणः नरेन्द्र मोदिनः विदेशयात्रा देशद्वयस्य सम्बन्धानां महत्त्वं द्योतयति। यात्रावधौ श्रीमोदी सर्वादौ राष्ट्रिय स्मारकम् उपेत्य वीरभटेभ्यः श्रद्धाञ्जलिम् अर्पयिष्यति। ततः परं प्रधानमन्त्री बांग्लादेशस्य राष्ट्रिय दिवस कार्यक्रमे मुख्यातिथित्वेन उपस्थास्यति। एतद्वर्षं बंगबन्धोः शेख मुजिबुर रहमानस्य जन्मशताब्दिवर्षत्वेनापि परिपाल्यते। एतदतिरिच्य प्रधानमन्त्री मोदी अद्य बंगबन्धु बापू संग्रहालयस्य संयुक्तरूपेणोद्घाटनमपि करिष्यति। The relationship has always been of extremely high priority for India. It is in fact one of our most prized and most important relationships. So from that standpoint, it is a particular pleasure to be able to say that India-Bangladesh ties are at their highest ever level since the 1970s. We can see this in the way in which there is complete political consensus in India of the importance of Bangladesh, the importance of a strong relationship with Bangladesh, and the importance of developing this relationship further. Our government, since 2014, has put in a lot of effort in this relationship. यात्रायाः द्वितीये दिने श्वः सांस्कृतिककार्यक्रमेषु सहभागेन समं प्रधानमन्त्री नरेन्द्र मोदी बांग्लादेशस्य राष्ट्रपतिना साकं संवादं करिष्यति। प्रधानमन्त्री द्वयस्य मिथः द्विपक्षीय संवादे आपदा प्रबन्धन, वाणिज्य, सांस्कृतिक सहयोग, स्वास्थ्य रेलादि विषयेषु सन्धयो भविष्यन्तीति सम्भाव्यते। भारतेन विदेशनीतौ प्रतिवेशी प्रथमं नीतिः प्रामुख्यं सन्धत्ते। सहैव बांग्लादेशेन सह भारतस्य सांस्कृतिकाः भावनात्मकाश्च सम्बन्धाः विद्यन्ते। अतः प्रधानमन्त्रिणः बांग्लादेश यात्रा महत्वपूर्णा विद्यते। Bangladesh is at the intersection of our Neighbourhood First and Act East policies. Today it is our largest development partner, our largest trade partner in the region, and is also the location of our largest visa operation in the world, probably the largest anywhere in the world. Despite the pandemic, both sides have been able to maintain a steady momentum in our ties.
We have also been able to make progress on a number of other significant areas. Our partnership in combating COVID-19, including the rollout of vaccines, our development partnership, enhancing connectivity, and increased cultural contacts. भारत बांग्लादेशयोः सम्बन्धः स्वाधीनता संग्रामपरस्य संघर्षस्य मुक्तेः समन्वितं रिक्थं दृढीकरोति। प्रधानमन्त्रिणः इयं यात्रा तस्मिन् समये भवति यदा तत्र शेख मुजिबुर रहमानस्य जन्मशताब्दी अर्थात् मुजीब बोर्शो इति परिपाल्यते। निजयात्रावधौ प्रधानमन्त्री बंगबन्धोः शेख मुजिबुर रहमानस्य समाधौ पुष्पाञ्जलिम् अर्पयिष्यति। शेख मुजिबुर रहमानः यः बांग्लादेशे बंगबन्धु नाम्ना प्रसिद्धः अस्ति। ध्येयं यत् शेख मुजिबुर रहमानः न केवलं बांग्लादेशस्य संस्थापकः आसीत्, प्रत्युत सः बांग्लादेशस्य प्रथमः राष्ट्रपतिः अपि आसीत्। तस्मै बांग्लादेशस्य राष्ट्रपिता उत जनकः अपि उच्यते। प्रधानमन्त्री मोदी शेख मुजिबुर रहमानस्य जन्मशताब्देः अवसरे तस्मै श्रद्धाञ्जलिम् अर्पयिष्यति। अन्येषु चापि कार्यक्रमेषु सः उपस्थितः स्थास्यति। बंगबन्धु शेख मुजिबुर रहमानस्य समाधिः तुंगीपारायां स्थापिता अस्ति, यत्र शनिवासरे प्रधानमन्त्री मोदी यास्यति। तत्र मुजिबुर रहमानस्य समाधौ पुष्पाञ्जलिमपि असौ अर्पयिष्यति। अवधेयमस्ति यत् बंगबन्धुना एव पाकिस्तानं विरुध्य प्रवर्तिते युद्धे अग्रणी भूमिका निभालिता आसीत्। हमारे बंधु देश हिसेबे हमने हमेशा भारत को एक अच्छे पड़ोसी देश के रूप में पाया है। हमारे स्वतंत्रता संग्राम में भारत का योगदान और सहयोग अनुकरणीय है और दुनिया के इतिहास में ऐसा उदाहरण कहीं देखने को नहीं मिलता है। इसीलिए हम बांग्लादेश के लोग सभी भारतवासियों का अभिनंदन करते हैं। আমরা भारतवासीকে अभिनंदन জানাচ্ছি। निजयात्रायाः द्वितीये दिने प्रधानमन्त्री ढाका नगरतः 90+100 किलोमीटर दूरस्थिते ओराकाण्डी-स्थले मतुआ समुदायस्य मन्दिरे अथ च 51 शक्तिपीठेषु सम्मिलिते जशोरेश्वरी मन्दिरे अपि गमिष्यति। भाषायाः संस्कृतेः च आधारभूतेन स्थापितयोः भारत बांग्लादेशयोः 50 वर्षाणां सम्बन्धेषु प्रधानमन्त्रिणः यात्रा देशद्वयस्य सम्बन्ध सुदृढीकरणाय महत्वपूर्णा भविष्यति। मन्दिरं मतुआ सम्प्रदायस्य आस्थायाः विशाल केन्द्रमस्ति। बांग्लादेशस्य ओराकाण्डी क्षेत्रे अस्मिन्नेव स्थले मतुआ सम्प्रदायस्य संस्थापकस्य हरिचात ठाकुरस्य जन्म अभवत्। मतुआ जनाः कथयन्ति यथा अयोध्या भगवतः रामस्य अथ च मथुरा श्रीकृष्णस्य धरास्ति, तथैव मतुआ जनेभ्यः ओराकाण्डी क्षेत्रस्य ठाकुरः। प्रधानमन्त्री नरेन्द्र मोदी द्विदिवसीय बांग्लादेश यात्रायाः पूर्वं प्रावोचत् यत् प्रसन्नताम् अनुभवामि, यतोहि कोविड-19 महामार्याः अनन्तरं प्रतिवेशि मित्रदेशस्य प्रथमा विदेशयात्रा वर्तते। बांग्लादेशेन सह भारतस्य सांस्कृतिकाः भाषासम्बद्धाः अथ च जनानां परस्परं सौहार्दं विद्यते। अहं तत्रत्ये राष्ट्रिय दिवस समारोहे सहभागं करिष्यामि। सममेव बांग्लादेशस्य राष्ट्रपितुं बंगबन्धोः शेख मुजिबुर रहमानस्य जन्मशताब्दी अपि परिपाल्यते। बंगबन्धुः गतशताब्दस्य प्रसिद्धजनेषु अन्यतमः अवर्तत, यस्य जीवनादर्शं जनान् प्रेरयति। अहं तुंगीपारा स्थिते बंगबन्धोः समाधेः दर्शनोत्सुकः अस्मि। अहं पुरातनपरम्परायाः 51 शक्तिपीठेषु अन्यतमे प्राचीन जशोरेश्वरी काली मन्दिरे देव्याः कालिकायाः पूजायै अपि उत्सुकः। विशेषरूपेण अहम् ओराकण्डी क्षेत्रे मतुआ समुदायस्य प्रतिनिधिभिः साकं संवादाय प्रतीक्षारतः अस्मि, यतः श्री श्री हरिचन्द्र ठाकुरेण निज पवित्र सन्देशस्य प्रचारो विहितः। शास्त्रीय संगीत गायकः पद्मभूषण पंडितः अजोय चक्रवर्ती बंगबन्धु शेख मुजिबुर रहमानस्य जन्मशताब्दीम् उपलक्ष्य अथ बांग्लादेशस्य 50तमे स्वतन्त्रता दिवसोपलक्ष्ये एकं नूतनं रागं मैत्री इति रचितवान्। पटियाला कासुर समूहस्य दक्षिण संगीतज्ञद्वारा रचितः नवः रागः भारत बांग्लादेशयोः मित्रतायाः द्योतकः, अतः मैत्री नाम्ना अभिज्ञातः अस्ति। एक राग में तैयार किया
राग का नाम है मैत्री। मैत्री मीन्स फ्रेंडशिप। बांग्लादेश की प्रधानमंत्री भी वहाँ होंगे, भारत के प्रधानमंत्री जी भी होंगे। तो इन दोनों के सामने मैं यही बोलना चाहता हूँ कि संगीत के जरिए हमारे ये दोनों देश बहुत नज़दीक आ जाए और बहुत करीब हो जाए, और प्रेम, भक्ति, श्रद्धा, विश्वास जो वैल्यूज़ है हमारा पूरब का, वो वैल्यूज़ बहुत बढ़ जाए संगीत के जरिए। केन्द्रीय गृहमन्त्री वरिष्ठः भाजपा नेता च अमित शाहः अद्य असमे 4 जनसभाः सम्बोधयिष्यति। अमित शाहस्य अद्य प्रदेशे प्रथमा जनसभा कमलपुरे भविष्यति। अनन्तरं सः मध्याह्ने जागीरोड स्थले जनसभां सम्बोधयिष्यति। पथराखण्डी सिलचरयोश्चापि अमित शाहः निर्वाचन प्रचारं करिष्यति। पश्चिम बंगाले विधानसभा निर्वाचनस्य 6ष्ठ चाक्रिक मतदानाय अद्य अधिसूचना प्रख्यापयिष्यते। अपरतः 4थ चरणाय नामांकनस्य प्रत्यावर्तनाय अद्य अन्तिमं दिनं वर्तते। अवधेयमस्ति यत् पश्चिम बंगाल विधानसभा निर्वाचनस्य प्रथम चरणाय श्वः मतदानं भविष्यति। संसदः वित्तसंकल्पना पत्रक सत्रं श्वः समाप्तं जातम्। लोकसभायां 14,100मिता अथ च राज्यसभायां 90मिता उत्पादकता जाता। संसदः द्वयोः सदनयोः 18 विधेयकानि पारितानि। आयव्ययपत्रकं च अभ्युपगतम्। 5 राज्येषु विधानसभा निर्वाचनकारणात् सत्रं समयात् प्रागेव समाप्तिं गतम्। संसदः द्वयोः सदनयोः ह्यः सत्रस्य अन्तिमे दिवसे अपि बहूनि कार्याणि जातानि। लोकसभायां ह्यः प्रश्नकालावसरे महत्वपूर्ण प्रश्नानाम् उत्तराणि प्रदत्तानि। केन्द्रीय मन्त्री नितिन गडकरी कथितवान् यत् प्रशासनं प्रदूषणस्य न्यूनतायै महत्वपूर्णान् पदक्षेपान् समुत्थापयति। देशे युद्धस्तरे प्रवर्तमानं कोविड-19 सूच्यौषधाभियानं जवीयस्या गत्या प्रचलति। एतदभियानान्तर्गतं साम्प्रतं 46,5 कोटितोप्यधिकेभ्यः जनेभ्यः सूच्यौषधं प्रदत्तम्। अस्य सूच्यौषधाभियानस्य 69तमे दिवसे ह्यः 20,000,015 सूच्यौषधं वितरितम् अस्ति। अपरतः महाराष्ट्रं, पञ्जाबं, केरलं, कर्णाटकं, छत्तीसगढं, गुजरातं चेति 6 राज्येषु कोरोना प्रकरणानि तीव्रगत्या वर्धितानि। एकस्मिन्नेव दिवसे नूतन प्रकरणेषु 80% वृद्धिः अंकिता। भारत इंग्लैण्डयोर्मध्ये क्रीडिष्यमाणायाः एकदिवसीय क्रिकेट स्पर्धामालायाः द्वितीया स्पर्धा अद्य पुणे नगरे भविष्यति। प्रथमे द्वन्द्वे भारतम् इंग्लैण्डदेशं 66 धावनाङ्कैः पराजितवत्। अपि च श्रृंखलायां 0 विरुध्य एकाङ्केन अग्रत्वं सन्धारयति। एकतः भारतम् इमां स्पर्धां विजित्य श्रृंखलां जेतुं प्रयासं करिष्यति। अपरतः इंग्लैण्डदेशः स्पर्धायां स्वीयं वर्चस्वं स्थापयितुं क्रीडाङ्गणे विजयाय अवतरिष्यति। चिन्तास्पदं वर्तते यत् भारतस्य क्रीडकः श्रेयस अय्यरः प्रथमायां क्रीडायां व्रणितो भूय श्रृंखलातो बहिर्भूतः। रोहित शर्मणः विषये अपि संशयः अस्ति। श्रेयस अय्यरः इत्यस्य स्थाने सूर्यकुमार यादवः एकदिवसीय स्पर्धार्थम् अवसरं प्राप्तुं शक्नोति। युवक्रीडकः असौ 20-20 स्पर्धामालिकायां भव्यं प्रदर्शनं कृतवान् अस्ति। अपरः इंग्लैण्डदेशाय अपि आवश्यकं वर्तते यत् तद्दलीयाः क्रीडकाः सुष्ठु प्रदर्शनं कुर्युः। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।